ध्येयं सदा परिभवग्नमभीष्टदोऽहम् तीर्थास्पदं शिवभिरिञ्चिनुतं शरण्यम् वृत्यार्तिहं प्रणतपालभवाधिपोतम् वन्दे महापुरुषते चरणारविन्दम्

सुन्दरमुखादरविन्देत्रा कृष्णात् परं किमपि तत्त्वमहं न जाने नारायणं नमस्कृत्य नरञ्च एव नरोत्तमम् देवीं सरस्वतीं व्यासम् ततो जयमुदीरये रोहिणी च महाभागा नंदगोपाभिनंदता व्यचरद व्यवास्र कंठाबरण भूषिता नंदो महामना वालोधन मागदबन्दिभ्यो हिन्ये विद्योपजीविनः गोपान् गोकुलरक्षायां निरूप्य मधुरां गतः नन्दः कंसस्य वार्षिक्यं करं दातुं कुरु ंसेन प्रयिता घोरा पूतना बालघातिनी शिशूंश्चचार निघ्नन्ति पुरग्रामव्रजादिषु पूतना लोकबालग्नि राक्षसी रुधिराशना जिघांसयापि हरये स्तनं दत्वापसद्गतिम् अहो बकीयं स्तनकालकूटम् जिघांसया पाय यदप्यसाध्वी लेभि गतिं धातृचितां ततोऽन्यम् कं दयालुं शरणं व्रजेम य एद्भूतना मोक्षम् कृष्णस्यार्वकमद्भुतम् शृणुयात् श्रद्धया मर्त्यो गोविन्दे लभते रतिं गोविन्दे लभते रतिम् तमन्तरिक्षात् पतितं शिलायां वत्सान्मुञ्चन् क्वचिदसमयी क्रोशसञ्जातः सः स्तेयं स्वाद्वद्यतदधिपयः कल्पितैस्तेययोगैः मर्कान् भोक्षन् विभजति स चेत् नातिभाण्डन् विनत्ति द्रव्यालाभे सगृहकुपितो यात्युपक्रोशतोका वाणी गुणानुकथने श्रवणोकथायां हस्तश्च कर्मसु मनस्तव पादयोर्णः स्मृत्यां शिरस्तव निवास जगत दृष्टि दृष्टिसतां दर्शने स्तु भवत्तनूना यावदवत्स पवत्स काल्पकवपुर्यावद् कराङ्ग्रादिकं यावद यावद्विभूषाम्बरम् यावच्छीलगुणाभिदाकृतिवयो यावद, यावद विहारादिकं सर्वं विष्णुमयं गिरोङ्गवदज सर्वस्वरूपो बभौ डते ब्रवपुषे तडिदम्बराय परिपे चलसन्मुखाय वन्यश्रजे कवलवे त्रविषा नेणुन लक्ष्मश्री मृदुपते पशुपांगजाय हेमंत ऋतूचं आगमन होत कडाक्याची थंडी आहे पण या सर्व गोपिका ज्या कुमारिका होत्या या सकाळी लवकर उठायच्या आणि यमुनीवर स्नान करण्याकरता जायच्या यमुनीवर स्नान करायचं आणि कात्यानी मातेची पूजा करायच्या कातयनी मातेला हा जोडून प्रार्थना काय्या कात्यायनी महामाई महायोगिन्यधीश्वरी नन्दगोपसुतं देवी पतिं मे कुरु ते नमः इति मन्त्रं जपन्त्यस्यात् पूजा चक्र कुमारिका भागवतातला हा जो श्लोक आहे ना हा एक मंत्र आहे हा मंत्र कोणी म्हणायचा जी मुलगी अविवाहित आहे आणि तिच्या विवाह करता काहीतरी अडथळे निर्माण होत आहेत लोक मुलं येतात पाहून जातात तरी सुद्धा नाही सांगून देतात सर्व काही व्यवस्थित होत पण नकार येतो जिच्या विवाहामध्ये काही अडथळा निर्माण होत असेल मुलीच्या तर तिने या मंत्राचं अनुष्ठान करावं दररोज सकाळी स्नान झालं की जेवढा वेळ असेल तेवढा वेळ अकरा एकवीस एकशे आठ या मंत्राचं उच्चारण करावं कोणता मंत्र परत सांगतो कात्यायनी महामाये महायोगिन्यधेश्वरी नंद गोप देवी पतिमे कुरुते नमः हे कात्यायनी माते हे योगिनी आदेश्वरी हे महामाये नंदाचा मुलगा कृष्ण आम्हाला पती रूपामध्ये प्राप्त व्हावा असं तुम्ही आम्हाला वरदान द्या कथ्यता पिता मख भगवंत म्हणतात बाबा इंद्राची पूजा का करायची इंद्राची पूजा केल्यानंतर फायदा काय नंद बाबा फायदा सांगता पर्जन्यो भगवान इंद्रो मेघास्त्यामूर्तय ते भी जीवानाम जीवाना प्रीणनम जीवनमय

कृत्वा गोवर्धनाचलं दधारलीलया कृष्ण छत्राकमिव बालकः बालकः इव विशोधसत्वं तव धामशान्तं विशोधसत्वम् वधाम शन्तं तपोमयं द्वस्तरजस्तमस्कं मायामयोऽयं गुणसंप्रवाहो न वीद्यते ते ग्रहणानुबन्ध ऋषोदसत्वं तवधाम शन्तं तपोमयं द्वस्तरजस्त जगतामधीशो दुरत्ययकाल उपातदण्डहिताय स्वेच्छा तनुभि समीहसि मानं विधुन्वन जगदीश मानिना एकादश्याम निराहार समभ्यर्च जनार्दन स्नातुम् नन्दस्तु कालिन्द्याम् द्वादशां जलमाविश अद्य मे निवृतो देवो दैवार्थोऽधिगत प्रभो त्वत्पादबाजो भगवन् न पारमध्वजह। अजानता मामकेन मूढेना कार्यवेदिना आनीतोऽयं तव पिता तद्भवान् क्षन्तुमर्हति तद्भवान् क्षन्तुमर्हति भगवान् पिता रात्री शरदोत्फुल्लमल्लिकः वीक्षरन्तु मनश्चक्री योगमायामुपाश्रिताः निशम्यगीतं गीतं तदनङ्गवर्धनं निशम्यगीतं तदनङ्गवर्धनं व्रजश्रिया Yeah, yeah. yeah. लिम्पन्त्यप्रमुजन्त्यन्या अञ्जन्त्यकाश्च लोचने व्यत्यवस्त्राभरणा काश्चित्कृष्णान्तिकं ययुः ता वार्यमानवः पतिभिः पितृभिः भ्रातृबन्धुभिः गोविन्दापहृतात्मानो न निवर्तन्त मोहिताः हति भवान् गदितुं नृशौसन् सन्त्यज प सर्वविषयांस्तव पादमूलम् भक्ताभजस्व दुरवग्रमा त्यजस्मान् देवो यथादिपुरुषो भजते मुमुक्षुन् चित्तम् सुखेन भवता परुतं गृहेषु यन्निर्विशत्युतकरावपि गृहकृते पादौ पदं न चरतस्तव पादमूलात् यामः कथं व्रजमथो गर्वाम किं वा पाहु प्रसार परिरम्भकराल कोरु निवेस्तनालभनर्म नखाग्रपातैः श्वेल्यावलोकः सितैर्व्रज सुन्दरीणा उत्तम्भयन् चकार रमयाञ्चकार चकार गोप्य उचुहू। जयति तेदिकम् जन्मना व्रजायत दृशा सुरतनातते अशुकदासिका नरदनेग्नतो यत्ति सुजातचरणाबुहंस्तनेषु ीता शनैः प्रियदधिमहि कर्कशेषु तेनाटवीमटसि तद्व्यथते न किं स्वी युषान्नः इति गोप्य प्रगायन्त्य प्रलप्यन्त्यश्च चित्रधा रुरुदु सुस्वरं राजन् कृष्णदर्शनलालसा कृष्ण दर्शनाच्या लालसेने त्या गोपिका जेव्हा सुस्वरामध्ये रडू लागल्या तेव्हा भगवान परमात्म्याला धीर धरला गेला नाही आणि भगवान परमात्मा प्रगट झाले तासा छौरी स्मयमान मुखांबुजतांबर धर श्रग्वी

श्रद्धान्वितोऽनुशृणुयादथ वर्णयेद्य भक्तिं परां भगवती प्रतिलव्य कामम् रुद्रोगमाश्वपहिनोत्यचिरे चिरेन धीरा राजा सिद्ध भीष्मको नाम विदर्भाधितीर्म चवरानना या सुदेव ब्राह्मणाने रुक्मिणी मातेच पत्र वाचायला सुरुवात केली श्रुत्वा गुणान भुवन सुंदर शृणवता निर्विश कर्ण रूपं दृशां दृशिमतामखिलार्थलाभम् त्वय्यच्युता विशति चित्रमपत्रपमे अन्तः पुरान्तरचरिमणिहत्यबन्धुन् स्वामुद्वहे कथमिति प्रवदामुपायं पूर्वे दुरस्ति महति कुलदेवी यात्रा यस्यां बहिर्नववधू गिरिजामुपेया नमस्ते स्वसंतानयुतां भीक्षण स्वसंतान युता शिवागवान कृष्ण रुक्मिणी मातेच्या मोठ्या भावाने प्रतिज्ञा केली अहत्वा समहरे कृष्ण कुंडी नामन प्रविक्ष आणि सुंदर अशा प्रकारे त्या रुक्मिणी मातेने शृंगार करायला सुरुवात केलीये मेहंदी रचाये रे कृष्ण

भवान् नारायणसुतः शम्बरेणावृतो गृहात् अहं ते दिकृत्कृता पत्नी रतिकामो भवान् प्रभो अहं देवस्य सवितुर् दुहिता पतिमिच्छति विष्णुं वरेण्यवरदम् तपः परममास्थिता नृगो नाम नरेन्द्रोऽहम् प्रभो दानेष्वाख्यायमानेषु यदिति कर्णमस्पृशन् पयस्विनीस्तरुणीशीलरूपा गुणोपपन्ना कपिला हेम न्यायार्जिता रोप खुरा तो म्हणजे भागवतातला एक मंत्र आहे किती मनुष्य संकटामध्ये असला तर त्या संकट काळामध्ये त्यांनी या मंत्राचा जप करावा कृष्णाय वासुदेवाय य वासुदेवाय हरये परमात्मने हरये परमात्मने प्रणत प्रणतक्लेशनाशाय प्रणतक्लेशनाशाय गोविन्दाय नमो नमः गोविन्दाय नमो नमः मनुष्य दुखात् असला काही पीडा असली काही संकटात असला की या मंत्राचं जप केल्यानंतर भगवान परमात्मा सर्व दुःखातून कष्टातून पीडेतून भगवान परमात्मा त्याला मुक्त करतात हा संकट मोचक असा हा मंत्र आहे शुकदेवजी म्हणतात परीक्षित कृष्ण सखा ब्राह्मणो ब्रह्मवित्तमहा विरक्त इंद्रिया प्रशान्तात्मा जितेन्द्रियः कृष्णस्य आसीत् स का कश्चित् दरिद्रासीदमाना सा वेपमानाभिगम्य च दास्यति द्रविणं भूरि सीदते ते कुटुम्बिनी धुना द्वारवत्यां याचित्वा चतुरोमुष्टिन् विप्रान् पृथक्तण्डुलान् चैलखण्डेन तान् बद्ध्वा भरते प्रादादुपायनम् अधनोऽयं धनं प्राप्य मादुनुच्चैर्नमां स्मरेत् इति कारुणिको नूनम् தன பூரி நாடுமேதார शिव हे वमी चुपे गिला गया द्वारका देश भगवान की वंशी विभूषित करार नवनी र पिताम्बरा दरुणबिम्बफला धरुष्ठर्णेन्दुसुन्दरमुखादरविन्दनेत्रा कृष्णा तत्वमहं न जाने जय जय श्री राधारमण जय जय किशोर जय गोपी चित जे जे चोर प्रभो जय जय मखन चो बुरवृंदवन की जय श्रीमद्भागवत महापुराण जय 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 श्री राधे श्री राधे राधे गोविंद गोविंद राधे राय राधे गोविंद गोविंद राधे राधे राधि गोविंद गोविंद राधे राधे तो कन्हैया लाल की जय जय श्री राधे शा